नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी भारतराष्ट्रात् श्रीलंका राष्ट्रं प्रति 40,000 रूप्यकाणि व्ययीकृत्य नूतन सेतोः साध्यता പഠനം करोति। പഠനം अन्तिमघट्टे एव इति श्रीलंका राष्ट्रपतिः श्री रनिल विक्रमसिंघे महोदयः प्रस्तावयति स्म। अतीतवर्षे भारतराष्ट्रमागतं श्री रनिल विक्रमसिंघ महोदयम् एतद् विषये प्रधानमन्त्रिणा नरेन्द्रमोदिना साकं सम्भाषणं कृतवान् च। आगामिनि वारे श्रीलंका सन्देशनार्थं विदेशकार्यमन्त्रिणः श्री जयशंकर महोदयस्य सन्देशनवेलायां पूर्णचर्चां नयेत् इति कथ्यते। भारतराष्ट्रात् श्रीलङ्कादेशस्य ट्रिङ्गोमाली कोलम्बो नौस्थाननगरान् बन्धितुमेव पद्धत्याः आशयः। तमिळ्नाडुराज्यस्य रामेश्वरात् 23 किलोमीटर् दूरे एव सेतोः दैर्घ्यं भवेत्। 40,000 रूप्यकाणि व्ययीकृत्य आगामिनि पद्धत्याः एष्या विकसन वित्तालयानाम् आर्थिकसाहाय्यं वाग्दानं कृतं च। अस्य सेतोः निर्माणात् परं द्वावपि राष्ट्रयोः उभये वस्तुसञ्चारं सुगमरीत्या कर्तुं शक्यते। ऊर्ज विनोद सञ्चार सांस्कृतिक मेखलासु उभयराष्ट्रयोः नव ऊर्जं लभ्येत इति कथ्यते। केरळराज्यस्य स्वप्नपद्धत्याः विഴിഞ്ഞം नौनिस्थानस्य राष्ट्रसमर्पणम् आगामिनि मासे मे मासस्य द्वितीयदिने प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः निर्वहणं करिष्यति इति वार्ता। नौनिस्थाने प्रत्येकरीत्या सज्जितवेदिकायामेव कार्यक्रमः आचरति। विशिष्टव्यक्तीनां स्वीकरणनामक्रमः इतःपरं न कृतम्। अस्य नौनिस्थानस्य चालक अधिकारिणः अदानी एयरपोर्ट ट्रस्ट भवति। धन्यवादः।